गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। दशो विरिञ्जतनयोतमनोस्तनूजां लप्त्वे प्रसूतिमिह षोडशचापकन्याः धर्मे त्रयोदशदतौ पितृषूष्वदां च स्वाहां हविर्भुजि सदीं गिरिशे त्वदंसे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिताः कृतधूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौकाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अण्वाचरन् उपतिशन्नभिमोषधर्मं त्वं प्रातृमान् पदरिका श्रममत्यवात्सीः सक्रोददे समदभोपलनिस्सहात्मा दिव्याङ्कणा परिवृतं प्रजिकायमारम् कामो वसन्तमलया निलबन्तुशाली कान्ताकटाक्षविसिकैर्विकसत्विलासैः विद्यन्मुहुर्मुहुरकम्बमुदीक्ष्य सत्त्वां भीतस्त्वयात जगते मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसन्त्विह जुषत्वमिति ब्रुवाणः त्वं विस्मयेन परिदस्त्वस्तुवताम् अदेशां प्रादर्शयस्वपरिचारक गाधराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वत्तासिका परिमले किल मोहबापुः तत्तां त्वया च जगृह त्रैत्रभयैव सर्वस्वर्वासि गर्वसमनीं पुनरुर्वसीं ताम् दृष्ट्वोर्वसीं तव कदां च निशम्य चक्रः पर्याकुलो जनिभवन्महिमावमर्षात् एवं प्रशान्तरमणीयतरावधारात् त्वत्तोदिको वरद कृष्णधनुस्त्वमेव दक्षस्तु धातुरधिलालनया रजोऽन्तो नात्यातृदस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धसभवत्तनुमेव सर्वं यज्ञे च वैरपिशुने स्वसुधां यमानीन् कृत्तेशमत्तिदमगः सदुकृत्तशीर्षः देवप्रसादिदहरादु अदलप्तजीवः त्वत्पूरितक्रतुवरः पुनराभशान्तिं सत्त्वं प्रशान्तिकरबाहिमरुत्पुरेश गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।